श्री गणेशाय नमः। अथ श्री आदित्य हृदय स्तोत्रम् विनियोगः। ओम अस्य श्री आदित्य हृदय स्तोत्र मंत्रस्य श्री अगस्त ऋषिः अनुष्टुप् छन्दः। श्री आदित्य हृदय भूतो भगवान ब्रह्मा देवता। ओम बीजाम रश्मिमतिरीति शक्तिः। ओम तत्सवितुरित्यादि गायत्री कीलकाम निरस्ता शेष विघ्नतया ब्रह्म विद्या सिद्धौ सर्वत्र जय सिद्धौ च विनियोगः। ततो युद्ध परिश्रान्तां समरे चिन्तया स्थितां रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितां दैवतस्य समागम्य दृष्टुमभ्यागतो रणम् उपागम्य ब्रवीत्रां मगस्तो भगवास्तदा राम राम महाबाहो शृणुगुह्यं सनातनाम् येन सर्वान् नरीन् वत्सा समरे विजयस्यसि। आदित्य हृदयं पुण्यां सर्वशत्रुविनाशनां जयावहं जपे नित्यं अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तां समुद्यन्तां देवासुरनमस्कृतां पूजयस्व विशस्वन्तां भास्करं भुवनेश्वरं सर्वदेवात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कंदः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यमांपतिः पितरो वशवो साध्या दशनो मरुतो मनुः वायुर्वह्निः प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर् हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिम्रोन्मथनः शम्भुस् त्वष्टा मार्तण्डः सुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋखयजुः शामपारगः धनवृष्टिरपामित्रु विन्ध्यवीधिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभूद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तुते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जय भद्राय हरस्वाय नमो नमः नमो नमः सहस्रांशु आदित्याय नमो नमः नमग्राय वीराय शारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहने विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे
नाशयत्तेष वैभूतां तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम् वेदासकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयान् पुरुषः कश्चिन् नावसीदति राघव पूजस्येनमैकाग्रो देवदेवां जगत्पतिम् एतत् त्रिगुणितां जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहु रावणं तं जहिष्यसि एवमुक्ता तदागस्तु जगाम स यथा गताम् एतत् श्रुत्वा महातेजा नष्टशोका भवत्तदा धारयामासु प्रीतु राघवः प्रयात्मवान् आदित्यां प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविरवदन्निरीक्षरामं मुदितमना परमं प्रहस्यमाणः निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति श्री आदित्याय नमः। ततो युद्धपरिश्रान्तां समरे चिन्तया स्थितां रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितां दैवतस्य समागम्य दृष्टुमभ्यागतो रणम् उपागम्य ब्रवीत्रां मगस्तो भगवास्तदा राम राम महाबाहो शृणुगुह्यं सनातनां येन सर्वान्नरीन् वत्सा समरे विजयस्यसि आदित्यहृदयं पुण्यां सर्वशत्रुविनाशनां जयावहं जपे नित्यां अक्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यां सर्वपापप्रणाशनां चिन्ताशोकप्रशमनां आयुर्वर्धनमुत्तमां रश्मिमन्तां समुद्यन्तां देवासुरनमस्कृतां पूजयस्व विशस्वन्तां भास्करं भुवनेश्वरां सर्वदेवात्मको हेष तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यमांपतिः पितरो वशवो साध्या दशनो मरुतो मनुः वायुर्वह्निः प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिम्रोन्मथनः शम्भुस्त्वष्टा मार्तण्डः सुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋखयजुः शामपारगः धनवृष्टिरपामित्रु विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभूद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन् नमोऽस्तु ते नमः पूर्वाय गिरये
पश्चिमायाद्रै नमः। ज्योतिर्गणानां पतये दीनाधिपतये नमः। जयाय जय भद्राय ह्रस्वाय नमो नमः। नमो नमः सहस्रांशु आदित्याय नमो नमः। नमग्राय वीराय शारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्तंडाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वहने विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे। नाशयत्तेष वैभूतां तदेव सृजति प्रभुः। पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम्। वेदासकृतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः। एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च। कीर्तयान् पुरुषः कश्चिन् नावसीदति राघव। पूजस्येनमैकाग्रो देवदेवां जगत्पतिम्। एतत्त्रिगुणितां जपत्वा युद्धेषु विजयस्यसि। अस्मिन् क्षणे महाबाहु रावणं त्वं जहिष्यसि। एवमुक्ता तदागस्तु जगाम स यथा गताम्। एतच्छ्रुत्वा महातेजा नष्टशोकाभवत्तदा। धारयामासु प्रीतु राघवः प्रयात्मवान्। आदित्यां प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान्। तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमात्। सर्वयत्नेन महता वधे तस्य धृतो भवात्। अथ रविरवदन्निरीक्षरामं मुदितमना परमं प्रहस्यमाणः। निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। श्री आदित्याय नमः। ततो युद्धपरिश्रान्तां समरे चिन्तया स्थितां रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितां। दैवतस्य समागम्य दृष्टुमभ्यागतो रणम्। उपागम्य ब्रवीद्रां मगस्थो भगवास्तदा। राम राम महाबाहो शृणुगुह्यं सनातनाम्। येन सर्वान्नरीन् वत्सा समरे विजयस्यसि। आदित्यहृदयं पुण्यां सर्वशत्रुविनाशनां। जयावहं जपे नित्यां अक्षयं परमं शिवं। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनां। चिन्ताशोकप्रशमनाम् आयुर्वर्धनमुत्तमाम्। रश्मिमन्तां समुद्यन्तां देवासुरनमस्कृतां। पूजयस्व विशस्वन्तां भास्करं भुवनेश्वरां। सर्वदेवात्मको हेष तेजस्वी रश्मिभावनः। एष देवासुरगणा लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः। महेन्द्रो धनदः कालो यमः सोमो ह्यमांपतिः। पितरो वशवो साध्या दशनो मरुतो मनुः। वायुर्वह्निः प्रजाप्राणा ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान्।
सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिम्रोन्मथनः शम्भुस्त्वष्टा मार्तण्डः सुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋखयजुः शामपारगः धनवृष्टिरपामित्रु विन्ध्यवीथिप्लवाङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभूद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जय भद्राय ह्रस्वाय नमो नमः नमो नमः सहस्रांशु आदित्याय नमो नमः नमग्राय वीराय शारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहनै विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतां तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम् वेदासकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयान् पुरुषः कश्चिन् नावसीदति राघव पूजस्येनमैकाग्रो देवदेवां जगत्पतिम् एतत्त्रिगुणितां जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहु रावणं त्वं जहिष्यसि एवमुक्ता तदागस्तु जगाम स यथा गताम् एतच्छ्रुत्वा महातेजा नष्टशोकाभवत्तदा धारयामास सुप्रीतो राघवः प्रयात्मवान् आदित्यां प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतो भवात् अथ रविरवदन्निरीक्षरामं मुदितमना परमं प्रहस्यमाणः निशिचरपतिसंशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति श्री आदित्याय नमः। ततो युद्धपरिश्रान्तां समरे चिन्तया स्थितां रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितां दैवतस्य समागम्य दृष्टुमभ्यागतो रणम् उपागम्य ब्रवीत्रां मगस्थो भगवास्तदा राम राम महाबाहो शृणुगुह्यं सनातनां येन सर्वान् नरीन् वत्सा समरे विजयस्यसि आदित्यहृदयं पुण्यां सर्वशत्रुविनाशनां जयावहं जपे नित्यां अक्षयं परमं शिवं
सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विशस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यमां पतिः पितरो वशवो साध्या दशनो मरुतो मनुः वायुर्वह्निः प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिम्रोन्मथनः शम्भुः त्वष्टा मार्तण्डः सुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋखयजुः शामपारगः धनवृष्टिरपामित्रु विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभूद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जय भद्राय हरस्वाय नमो नमः नमो नमः सहस्रांशु आदित्याय नमो नमः नमग्राय वीराय शारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहनै विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतां तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम् वेदासकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजस्येनमैकाग्रो देवदेवां जगत्पतिम् एतत्त्रिगुणितां जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहु रावणं तं जहिष्यसि एवमुक्ता तदागस्तु जगाम स यथा गताम् एतच्छ्रुत्वा महातेजा नष्टशोका भवत्तदा धारयामासु प्रीतु राघवः प्रयात्मवान् आदित्यां प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता
वधितस्य धृतो भवात्। अथ रविरवदन्निरीक्षरामम् मुदितमना परमं प्रहस्यमाणः निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति श्री आदित्याय नमः। ततो युद्धपरिश्रान्तां समरे चिन्तया स्थितां रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितां दैवतस्य समागम्य दृष्टुमभ्यागतो रणम् उपागम्य ब्रवीत्रां मगस्तो भगवास्तदा राम राम महाबाहो शृणुगुह्यं सनातनां येन सर्वान् नरीन् वत्सा समरे विजयस्यसि आदित्यहृदयं पुण्यां सर्वशत्रुविनाशनां जयावहं जपे नित्यां अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनां चिन्ताशोकप्रशमनां आयुर्वर्धनमुत्तमां रश्मिमन्तां समुद्यन्तां देवासुरनमस्कृतां पूजयस्व विशस्वन्तां भास्करं भुवनेश्वरं सर्वदेवात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यमांपतिः पितरो वशवो साध्या यशनो मरुतो मनुः वायुर्वह्निः प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिम्रोन्मथनः शम्भुस्त्वष्टा मार्तण्डः सुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋखयजुः शामपारगः धनवृष्टिरपामित्रु विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभूद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जय भद्राय ह्रस्वाय नमो नमः नमो नमः सहस्रांशु आदित्याय नमो नमः नमग्राय वीराय शारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहनै विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतां तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम् वेदासकृतवश्यैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु
सर्व एष रविः प्रभुः एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयान् पुरुषः कश्चिन् नावसीदति राघव पूजस्येनमैकाग्रो देवदेवां जगत्पतिम् एतत् त्रिगुणितां जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहु रावणं त्वं जहिष्यसि एवमुक्ता तदागस्तु जगाम स यथा गताम् एतच्छ्रुत्वा महातेजा नष्टशोकाभवत्तदा धारयामास सुप्रीतो राघवः प्रयात्मवान् आदित्यां प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतो भवात् अथ रविरवदन् निरीक्षरामं मुदितमना परमं प्रहस्यमाणः निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति श्री आदित्याय नमः। ततो युद्धपरिश्रान्तां समरे चिन्तया स्थितां रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितां दैवतस्य समागम्य दृष्टुमभ्यागतो रणम् उपागम्य ब्रवीत्रां मगस्तो भगवास्तदा राम राम महाबाहो शृणुगुह्यं सनातनां येन सर्वान् नरीन् वत्सा समरे विजयस्यसि आदित्यहृदयं पुण्यां सर्वशत्रुविनाशनां जयावहं जपे नित्यां अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनां चिन्ताशोकप्रशमनां आयुर्वर्धनमुत्तमां रश्मिमन्तां समुद्यन्तां देवासुरनमस्कृतां पूजयस्व विशस्वन्तां भास्करं भुवनेश्वरां सर्वदेवात्मको हेष तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यमांपतिः पितरो वशवो साध्या दशनो मरुतो मनुः वायुर्वह्निः प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिम्रोन्मथनः शम्भुः त्वष्टा मार्तण्डः सुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋखयजुः शामपारगः धनवृष्टिरपामित्रु विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभूद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जय भद्राय हरस्वाय नमो नमः नमो नमः सहस्रांशु आदित्याय नमो नमः नमग्राय वीराय शारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः
ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहनै विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतां तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम् वेदासकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयान् पुरुषः कश्चिन् नावसीदति राघव पूजस्येनमैकाग्रो देवदेवां जगत्पतिम् एतत्त्रिगुणितां जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहु रावणं तं जहिष्यसि एवमुक्ता तदागस्तु जगाम स यथा गताम् एतच्छ्रुत्वा महातेजा नष्टशोका भवत्तदा धारयामासु प्रीतु राघवः प्रयात्मवान् आदित्यां प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविरवदन्निरीक्षरामं मुदितमना परमं प्रहस्यमाणः निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति श्री आदित्याय नमः ततो युद्धपरिश्रान्तां समरे चिन्तया स्थितां रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितां दैवतस्य समागम्य दृष्टुमभ्यागतो रणम् उपागम्य ब्रवीत्रां मगस्तो भगवास्तदा राम राम महाबाहो शृणुगुह्यं सनातनां येन सर्वान्नरीन् वत्सा समरे विजयस्यसि आदित्यहृदयं पुण्यां सर्वशत्रुविनाशनां जयावहं जपे नित्यां अक्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यां सर्वपापप्रणाशनां चिन्ताशोकप्रशमनां आयुर्वर्धनमुत्तमां रश्मिमन्तां समुद्यन्तां देवासुरनमस्कृतां पूजयस्व विशस्वन्तां भास्करं भुवनेश्वरां सर्वदेवात्मको हेष तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यमांपतिः पितरो वशवो साध्या यशनो मरुतो मनुः वायुर्वहिनिः प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिम्रोन्मथनः शम्भुस्त्वष्टा मार्तण्डः सुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी
ऋखयजुः शामपारगः धनवृष्टिरपामित्रु विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभूद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जय भद्राय ह्रस्वाय नमो नमः नमो नमः सहस्रांशु आदित्याय नमो नमः नमग्राय वीराय शारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहनै विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतां तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम् वेदासकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयान् पुरुषः कश्चिन् नावसीदति राघव पूजस्येनमैकाग्रो देवदेवां जगत्पतिम् एतत्त्रिगुणितां जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहु रावणं तं जहिष्यसि एवमुक्ता तदागस्तु जगाम स यथा गताम् एतच्छ्रुत्वा महातेजा नष्टशोका भवत्तदा धारयामास सुप्रीतो राघवः प्रयात्मवान् आदित्यां प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराच्यम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमात् सर्वयत्नेन महता वधे तस्य धृतो भवात् अथ रविरवदन्निरीक्षरामं मुदितमना परमं प्रहस्यमाणः निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति श्री आदित्याय नमः ततो युद्धपरिश्रान्तां समरे चिन्तया स्थितां रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितां दैवतस्य समागम्य दृष्टुमभ्यागतो रणम् उपागम्य ब्रवीत्रां मगस्तो भगवास्तदा राम राम महाबाहो शृणुगुह्यं सनातनां येन सर्वान् नरीन् वत्सा समरे विजयस्यसि आदित्यहृदयं पुण्यां सर्वशत्रुविनाशनां जयावहं जपे नित्यां अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनां चिन्ताशोकप्रशमनां आयुर्वर्धनमुत्तमां रश्मिमन्तां समुद्यन्तां देवासुरनमस्कृतां पूजयस्व विशस्वन्तां भास्करं भुवनेश्वरां सर्वदेवात्मको हेष तेजस्वी रश्मिभावनः
एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यमांपतिः पितरो वशवो साध्या दशनो मरुतो मनुः वायुर्वह्निः प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिम्रोन्मथनः शम्भुस्त्वष्टा मार्तण्डः सुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋखयजुः शामपारगः धनवृष्टिरपामित्रु विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभूद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जय भद्राय हरस्वाय नमो नमः नमो नमः सहस्रांशु आदित्याय नमो नमः नमग्राय वीराय शारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहनै विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतां तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम् वेदासकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयान् पुरुषः कश्चिन् नावसीदति राघव पूजस्येनमैकाग्रो देवदेवां जगत्पतिम् एतत्त्रिगुणितां जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहु रावणं त्वं जहिष्यसि एवमुक्ता तदागस्तु जगाम स यथा गताम् एतच्छ्रुत्वा महातेजा नष्टशोकाभवत्तदा धारयामासु प्रीतु राघवः प्रयात्मवान् आदित्यां प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविरवदन्निरीक्षरामं मुदितमना परमं प्रहस्यमाणः निशिचरपतिसंशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति श्री आदित्याय नमः।